ऋषिरुवाच। शक्रादयः सुरगणा निहतेति वीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टभू प्रणतिनम्रशिरोधरा सा वाग्भिः प्रहर्ष पुलकोद्गमचारुदेहा देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूजां भक्त्या नता स्म विदधातु शुभानि सान यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीस्वयं सुकृतीनां भवनेष्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवानियानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समस्तजगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रया किलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारै मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषे विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्यजुषां निधान मुद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमात्रिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममरं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्ररतुमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भृकुटीकराल मुद्यच्छशाङ्कसदशच्छवियन्न सद्य प्राणान्मुमोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवती कुलानि। विज्ञातमेतदधुनैव यदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्ग। धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्याणि देवि सकलानि सदैव कर्मा व्यक्त्यादृतः प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननुदेवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थे स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। एभिर्हते जगदुपैति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान्विनिहंसि देवी। दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी। खड्गप्रभानिकरविस्फुरणैस्तथोऽग्रे शूलाग्रकान्तिनिवहेन दशोऽसुराणां। यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः। वीर्यं च हन्तृरुतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थं। केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकायतिहारिपुत्र। चित्ते कृपा समरनिष्ठुरता च द्रष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणा भयमभ्यपास्त मस्माकमुन्मदसुरारिभवं नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्जानी स्वनेन च। प्राच्यां रक्ष प्रतिष्ठां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि ते रक्षास्मांस्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुता सुरै दिव्यै कुसुमैनन्दनोद्भवैः अर्चितां जगतां धात्री तथा गन्धानुलेपनैः। भक्त्या समस्तैस्त्रिदशैर्दिव्यै धूपैः सुधूपिता प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच व्रियतां त्रिदशा सर्वे यदस्मत्तोऽभिवाञ्छितं। देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रु। रस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरि संस्मृता संस्मृता त्वं नो हिंसेथा परमापद। यश्च मर्त्यस्तवैरेभिः स्वां स्तोष्यत्यमलानने तस्य वित्तर्धैर्विभवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवे जगतोथे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तहिता नृप। इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देव शरीरेभ्यो जगत्त्रय हितैषिणी। पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भ निशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते। इति शक्रादयस्तुति सम्पूर्णम्।